यदा पठन् आसम् अथवा बाल्ये अथवा इदमिदानीं द्वित्रेषु वर्षेषु एतत् कार्यं मया करणीयम् इति सङ्कल्पितम् आसीत्। तत् कार्यम् अहम् अनेन प्रकारेण कृतवान् अस्मि। तत् पठनं स्यात्, लेखनं स्यात्, अध्ययनं स्यात् अथवा लोकव्यवहारे किमपि अन्यविषयाः स्युः, प्रवासः स्यात्, स्पर्धायां भागग्रहणं स्यात्, यत्किमपि भवतु तर्हि। परन्तु मया पूर्वं सङ्कल्पितं महाविद्यालय विश्वविद्यालयपक्षतः सूचना दत्ता, तदहं कृतवान् इति तत् न। तत्तु सूचना अस्ति, शिक्षकः इदानीं सूचनां दत्तवान् अहं कृतवान् इति, तद् न। परन्तु अहं स्वयं विचिन्त्य अहम् एतत् कार्यं कृतवान्। चिन्तनं मम एव, योजना मम एव, सर्वं मदीयमेव अस्ति, अन्यस्य कस्यापि तत्र हस्तक्षेपः नास्ति। तादृशं कार्यम् अहं कृतवान्। कोऽपि वक्तुं शक्नोति वा? यः कोऽपि भवतु, स्मरणे नास्ति, वक्तव्यं भवति, विस्मृतम् अभवत्, चिन्ता नास्ति। एतादृशं किञ्चित् स्मर्तव्यम्। इदानीं वयं संस्कृतम् अध्ययनं कुर्वन्तः स्मः। संस्कृताध्ययनं कृत्वा वयम् इतः तत्र गच्छेम कार्यार्थम्। उत्कलतः आगताः स्मः, वङ्गतः आगताः स्मः, आन्ध्रप्रदेश, तेलङ्गाणा, कर्णाटक एवं बहुभ्यः प्रान्तेभ्यः वयम् अत्र स्मः। पठनार्थम् अध्ययनार्थम् आगताः। अत्र कति वर्षाणि तिष्ठेम वयम्? अधिकाधिकं चेत् इदानीं वर्षद्वयं बि एड्, बि एड् अनन्तरं पुनः एम् एड् अस्ति, तद् वर्षद्वयं। केचन तत्रापि प्रविशन्ति चेत् इतोपि वर्षद्वयम् अधिकं। सामान्यतया इदानीं कति वर्षेभ्यः भवन्तः अत्र पठन्ति? अहं 5 वर्षेभ्यः अत्र पठन् अस्मि। तादृशाः केचन सन्ति, 5 वर्षेभ्यः पठन्तः केचन स्मः। ततोपि अधिकवर्षेभ्यः 7-8 वर्षेभ्यः पठन्तः। अन्ये सर्वेपि वर्षद्वयतः प्रथमवर्षे एव मम अत्र प्रवेशः, तादृशाः छात्राः बि एड् निमित्तमेव आगताः। तेषां संख्या एव अधिका। वयं सर्वेपि भिन्नभिन्नस्थानेषु अध्ययनं कृतवन्तः, शास्त्रीकक्षायाम्, आचार्यकक्षायां, सत्यं वा? अन्यत्र अध्ययनं कृत्वा अत्र अग्रे किं करिष्यन्ति? उद्योगं करिष्यन्ति। कुत्र? विद्यालये, महाविद्यालये। सत्यं वा? एवम्। अस्माकं जीवनस्य लक्ष्यं किं? मम जीवनस्य लक्ष्यं किमपि निश्चितमस्ति वा? वदतु, भवत्याः जीवनस्य लक्ष्यं वदतु। उत्थाय वदतु, एकवाक्येन वदतु। अध्यापिका जीवनस्य लक्ष्यम्। अनन्तरम् अन्यः कोऽपि वदति वा? मम जीवनलक्ष्यम् एतत्। सर्वेषां लक्ष्यम् एकमेव अस्ति वा? समानं नास्ति चेत् वदतु तर्हि। तस्याः जीवनलक्ष्यं स्पष्टमस्ति। अध्यापिका रूपेण मम जीवनं भवेत्। अन्येषां नास्ति चेत् मौनं सम्मतिलक्षणं, सर्वेषां समानमित्येव चिन्तनीयम्। अतिरिक्तम् अन्यत् किमपि अस्ति चेत् वदन्तु। हरि ओं। पृष्ठतः विद्यमानाः मित्राणि, भवतां जीवनलक्ष्यं किं? कोऽपि वक्तुं शक्नोति? उत्थाय वदतु, मम जीवनलक्ष्यम् एतदस्ति इति। मम जीवनलक्ष्यमस्ति अस्मिन् जन्मने संस्कृते भाषायाः सेवाकार्यं करणीयम् इति मम जीवनलक्ष्यमस्ति। मम पुरतः अन्यत् किमपि लक्ष्यं नास्ति। संस्कृतम् आश्रित्य सेवाकार्यं, समाजसेवाकार्यं, संस्कृतसेवाकार्यं करणीयम्। एतादृशं लक्ष्यं कस्यापि अस्ति वा भवताम्? अहं
संस्कृतं पठितवान् अस्मि, संस्कृतं ज्ञानम् आसादितवान् अस्मि। कतिचन वर्षाणि अहम् इदानीं संस्कृतक्षेत्रे अग्रे गन्तुम् इच्छामि, परन्तु तेन सह अहं मम जीवने इदानीं मम प्राध्यापकः अस्ति। तादृशानां प्राध्यापकानां निर्माणं करोमि।